नमः सर्वेभ्यः। अस्माकं समासवर्गे भवतां सर्वेषां स्वागतम्। अस्माकं विषयः अस्ति उपपदसमासः इति। तत्र सूत्रमस्ति उपपदम् अतिङ्। उपपदम् अतिङ् इति सूत्रेण उपपदसंज्ञकस्य तिङन्तस्य कृदन्तेन प्रातिपदिकेन यः समासः सः समासः उपपदसमासः इति। तदनन्तरम् उपपदम् इति संज्ञा कस्य भवति इति चेत् तत्रोपपदं सप्तमी स्तम् इति धातुः इति अधिकारे 51-91 इति आरभ्य तृतीयाध्यायस्य अन्तपर्यन्तं यानि सूत्राणि सन्ति तेषु सूत्रेषु यत् पदं सप्तमी विभक्तौ वर्तते तेन पदेन निर्दिष्टस्य वाचकपदस्य उपपदसंज्ञा भवति। तर्हि अस्माभिः द्रष्टव्यं कुत्र कुत्र सप्तमी विभक्तिः अस्ति, सप्तमी विभक्तिः उपपदसप्तमी अस्ति वा इति द्रष्टव्यम्। तर्हि तत्रोपदं सप्तमी स्तम् इत्यनेन सप्तमी स्तम् सप्तमी विभक्तौ यत् पदं तिष्ठति तत्र धातु अधिकारे तत् सति एव धातुतः प्रत्ययस्य विधानं भवति। उपपदसंज्ञकस्य उपस्थितौ एव तत्र इत्यनेन धात्वधिकारः इत्यपि अस्ति, सति सप्तमी अपि अस्ति। उपपदसंज्ञके सति उपपदसंज्ञके पदे सति धातुतः कश्चन कृत् प्रत्ययः विधीयते इति यत्र सूत्रार्थः। तदर्थम् अस्माभिः दृष्टं कर्मणि अण् इति सूत्रं। कर्मणि अण् इत्यत्र कर्मणि इति पदं सप्तमी विभक्तौ अस्ति। कर्मणि इति पदं तृतीयाध्याये धात्वधिकारे वर्तते। कर्मणि उपपदे सति कर्मणि इति पदं सप्तमी विभक्तौ अस्ति इति कृत्वा कर्मणि इत्यनेन निर्दिष्टं यत् पदं तस्य उपपदसंज्ञा भवति। उपपदसंज्ञके सति कर्मणि उपपदे सति धातुतः अण् प्रत्ययः भवति। कर्मणि उपपदे वर्तते चेदेव धातुतः। तर्हि कर्मणि इत्युक्ते कर्मपदं। यथा कुम्भं करोति इत्यस्य कुम्भम् इति कर्मपदं वर्तते। कृ धातुः कुम्भम् इति पदं कर्मपदम्, अतः कुम्भम् इति पदस्य उपपदसंज्ञा भवति। तादृशकुम्भम् इति पदम् उपपदरूपेण विद्यते चेत् तदानीं कृ धातुतः अण् प्रत्ययः। तर्हि अत्र केवलं कृ धातुः वा अन्यः धातुः वा इति चेत् शिष्टप्रयोगः एव प्रमाणम्। अन्यधातुः अस्ति वा इति तत्र शिष्टप्रयोगः सन्ति चेत् भवति। प्राधान्येन कर्मणि अण् इत्यत्र नगरकारः कुपकारः इत्यादीनि उदाहरणानि दीयन्ते। तत्सर्वम् अस्माभिः अधीतं। तर्हि इदानीं कुत्रचित् तृतीयाध्याये धात्वधिकारे सप्तमी विभक्ति विषयसप्तमी अथवा अन्यसप्तमी सप्तमीविभक्तिः निमित्तसप्तमी परसप्तमी विषयसप्तमी उपपदसप्तमी। उपपदसप्तमी तु सौत्री अस्ति। सौत्री इत्युक्ते टेक्निकल् टर्म् सूत्राधारेण अस्ति, लोके नास्ति। उपपदसप्तमी निमित्तसप्तमी इत्यपि अस्ति, बहुत्र निमित्तसप्तमी इति नास्ति। प्रायेण परसप्तमी एव बहुत्र भवति। विषयसप्तमी तु बहुत्र भवति। तर्हि किम् वक्तव्यमिति चेत् यत्र उपपदसंज्ञा भवति तदानीं तदाधारेण कश्चन कृत् प्रत्ययः विधीयते, तदानीं समग्रस्य उपपदसमासः भवति उपपदमति इत्यनेन। यदा कृत् प्रत्ययस्य विधानं भवति तदानीं तत्तु कृदन्तप्रातिपदिकं भवति। धातुतः कृत् प्रत्ययस्य उपपदसंज्ञकस्य उपस्थितौ धातुतः कृत् प्रत्ययः भवति चेत् धातुतः यः कृत् प्रत्ययः भवति तत्र तु कृदन्तप्रातिपदिकं भवति। कुम्भम् इति उपपदं सुबन्तं भवति। कुम्भं योगः कृयोगः अण् इति स्थितौ कुम्भम् इति उपपदं सुबन्तं कृयोगः अण् इति कृदन्तप्रातिपदिकम्। एतादृशप्रसङ्गे कुम्भं योगः कृयोगः अण् इत्यस्य उपपदसमासः भवति। कुम्भकार इति प्रातिपदिकं लभ्यते पुल्लिङ्गे कुम्भकारः। तत्र कुम्भम् इति पदं नास्ति, तर्हि केवलं कृ धातुतः अण् प्रत्ययः भवति वा इति चेत् न भवति। यदि वयं कुम्भयोगः कार इति वयं वदामः तदानीं कार इति तु अनेन कर्मणि अण् इति सूत्रेण कार इति पदं न लब्धं, परन्तु कार इति शब्दः भिन्नेन
तत्र घञ् अथवा अन्यप्रत्ययेन कार इति शब्दः लब्धः तदानीं कुम्भस्य कारः इति भवति तत्र कुम्भस्य कारः तत्र कुम्भम् इति कर्मपदम् अस्ति कृद्योगे कर्मणः षष्टि अतः कुम्भस्य कारः इति तत्र षष्टितत्पुरुषसमासः जायते अतः कारः इति सुबन्धं वर्तते चेत् तदानीं तत्र कर्मणि अण् इत्यनेन अण् प्रत्ययस्य विधानेन कारः अस्ति अतः एव तत्र उक्तमस्ति तत्र इत्यनेन उपपदसंज्ञकं वर्तते चेदेव धातुतः क्रियते सति सप्तमी इति अर्थः तत्र इत्यनेन यदि कारः इति सुबन्धं यदा निर्मितं तदानीं कारः इत्यस्य कुम्भम् इत्यनेन सह यदा समासः तदानीं तत्र कुम्भं कारः इति न भवति कुम्भस्य कारः इति भवति कुम्भस्य कारः इति षष्टिसमासः एव भवति उपपदसमासः न लभ्यते तत्र षष्टिसमासः भवति चेत् विकल्पेन भवति समासः सः व्यस्तप्रयोगः अपि भवेत् खलु कुम्भं करोति इति व्यस्तप्रयोगः कुम्भस्य कारः इत्युक्ते कुम्भं करोति इत्येव अर्थः व्यस्तप्रयोगः अपि भवेत् परन्तु षष्टिसमासप्रसङ्गे व्यस्तप्रयोगः भवति कुम्भं करोति अथवा कुम्भस्य कारः कुम्भकारः परन्तु अत्र किम् अस्ति इति चेत् यदा उपपदसमासः भवति तत्तु नित्यसमासः अस्ति तत्तु तु व्यस्तप्रयोगः न शक्यते कुम्भं करोति इति व्यस्तप्रयोगः नास्ति कुम्भकारः इति एव वयं वदामः अतः अत्र षष्टिसमासः न स्यात् उपपदसमासः एव स्यात् तदर्थम् उपपदसंज्ञकपदं वर्तते चेदेव कृदत्वः अण्प्रत्ययः तत्र सुबन्धं न जायते कार इति कृदन्तप्रातिपदिकं तेन सह कुम्भम् इत्येन सह समासः उपपदसमासः इदानीं तत्र प्रक्रिया कथमस्ति इति वयं जानीमः अपि एकवारं वयं पश्यामः प्रक्रिया कथं भवति तर्हि सरला भगिनी आरब्धुं शक्यते वा भगिनी कश्चन प्रश्नः कारः इति पदं पृथक्तया तिष्ठति वा अन्यत्र किमस्ति कारः इति पदम् अस्ति अस्ति वा अस्तु घञ् अथवा अन्यप्रत्ययः अस्ति किन्तु पृथक्तया तिष्ठति पदं तादृशप्रयोगः अस्ति कारः इति डुवर् इति अर्थः स्वीकुर्मः खलु तदानीं समासः नास्ति न एकपदमेव कार डुवर् एकपदमेव भवति समासपदं नास्ति समासः नास्ति घञ् यथा मया उक्तं घञ् प्रत्ययः कारः इत्युक्ते वदः इत्यर्थः अतः अपि भिन्नः निश्चयः कारः इत्युक्ते निश्चयः इत्यर्थः नमस्कारः भगिनी कृ धातुत इति इत्यस्मात् पठितव्यं सः ओके कृ धातुत अण् न श्रूयते भगिनी किञ्चित् अस्तु कृ धातुतः इदानीं श्रूयते न श्रूयते कृ धातुतः कृ धातुत अण् प्रत्यये सति कर्तृकर्मणो कृतिः इति सूत्रेण धातुतः न कृ धातुतः अण् प्रत्ययः न भवति तत्र यदि उपपदं नास्ति भवती मयम् आहूवति इति इदानीं पठितव्यं साधु पठति वा ओके क्षम्यतां पठतु परिचितं पठनमस्ति पठनमस्मि कृ धातुत अण् प्रत्यये सति कर्तृकर्मणो कृति इति सूत्रेण अनुक्ते कर्मणि षष्ठी विभक्ति भवति न तु द्वितीया अतः पठति आरम्भतः पठतु तत्र
कुम्भं करोति इति कुम्भकारः। अस्तु, कुम्भं करोति इति कुम्भकार। अत्र कर्म कुम्भम् इति उपपदे सति कर्मणि 3, 2, 1 इति न कुत्र पठति? टेबल् मध्ये यद् अस्ति सम्पूर्णतया पठतु। उपपदसमासस्य उदाहरणं कुम्भं करोति इति कुम्भकारः। कुम्भकारः इति समस्तपदस्य शास्त्रीयप्रक्रिया अधो लिखिता अस्ति। तद् नास्ति वा? भवत्याः पश्यतु। स्क्रीन् मध्ये तु सरला भगिनी यत् पठति तदेव अस्ति भगिनि। तदेव अस्ति भगिनि। ओके ओके, मम दोषः एव। अहं मम कम्प्यूटर् मध्ये पश्यन्ती अस्मि, परन्तु स्क्रीन् शेरिङ्ग् अन्यत्र अस्ति। एकक्षणम्। ओके, कुतः पर्यन्तम् अस्माभिः पठितमासीत् गतवर्गे? एतत् सर्वं पठितं खलु? ततः एव टेबल् तः एकवारं पठतु। टेबल् तः पठतु। टेबल् तः पठतु। टेबल् तः कुम्भं करोति इति उपपदसमासस्य उदाहरणं प्रथममस्ति कुम्भं करोति इति कुम्भकार। कुम्भं करोति इति कुम्भकार। कुम्भकार इति समस्तपदस्य शास्त्रीयप्रक्रिया अधो लिखिता अस्ति। अलौकिकविग्रहवाक्यं कुम्भयोग अं योग कृ। कुम्भ योग अम् इत्यस्य उपपदमतिङ् इति सूत्रेण उपपद संज्ञा कृत्वा कर्मणि अण् इति सूत्रेण कृ इति धातुत अण् इति प्रत्ययः विधीयते। अण् इति प्रत्ययः णित् अतः अचो ञणति इत्यनेन अजन्त अङ्गस्य अन्तिमवर्णस्य वृद्धिः भवति णिति ञिति प्रत्यये परे। अतः कारः इति रूपं निष्पन्नं भवति। कार इति शब्दः कृत्तद्धितसमासाच्च इत्यनेन सूत्रेण कृदन्तप्रातिपदिकम् अस्ति। कार इति शब्दः कृदन्तम् अस्ति इति कारणेन कर्तृकर्मणो कृतिः इति सूत्रेण कुम्भ इति शब्दस्य षष्ठी विभक्ति भवति। अर्थात् अण् प्रत्ययस्य आनयानार्थं विग्रहवाक्ये या द्वितीया विभक्ति आसीत् तस्य निवृत्तिः भूत्वा तस्याः स्थाने ङस् इति षष्ठी विभक्ति प्रत्यय आयाति। इदानीं समासस्य कृते द्वितीयं विग्रहवाक्यं करणीयं। कुम्भयोग ङस् योगकार इति विग्रहवाक्यम्। अग्रेपि पठामि कि एतदेकवारं वदतु भगिनि। अस्तु। उपपदसमासे उदाहरणमस्ति कुम्भं करोति इति कुम्भकारः। तो कुम्भं करोति इति कुम्भकार इति समस्तपदमस्ति। शास्त्रीयप्रक्रिया इदानीं दत्तमस्ति। वयमपि गतसप्ताहे दृष्टवन्तः। अलौकिकविग्रहवाक्यं कुम्भम् इति इत्यस्य भवति कुम्भयोग अं योग कृ धातुतः विधीयमानं धातु अस्ति। तदनन्तरं कुम्भ योग अम् इति अस्ति। उपपदमतिङ् इति सूत्रेण उपपदसंज्ञा कृत्वा कर्मणि अण् इति यत् सूत्रमस्ति तत् धातु अधिकारे अपि तत्रो सप्तमी उपपदं स्थितम्। अनेन तत्रोपदं सप्तमी स्थितम्। अनेन उपपदसंज्ञा भवति कर्मणि पदस्य। तो कुम्भम् इति पुनः उच्चारयतु सूत्रं। तत्रो सप्तमी स्थितं। न तत्रोपपदं सप्तमी स्तम्। सप्तमी स्तम्। प्रत्येकवारम् अहं दोषं करोमि। तत्रोपपदं सप्तमी स्तम् इति सूत्रेण कर्मणि अण् इति यत् सूत्रे कर्मणि इति सौत्री सप्तमी पद विभक्ति अस्ति। तो कर्मणि इत्यस्य भवति उपपदसंज्ञा अण् इति प्रत्ययनिर्दिष्टम् अस्ति। तत् कृ धातुतः
विधीयते तो इदानीं कृ धातुतः यदि अस्माकं अलौकिकविग्रहवाक्यम् अस्ति कुम्भ योग अम् इति विभक्ति योजनेन कुम्भयोग अम् योग कृ धातु इति कुम्भयोग अम् इति भवति। इदानीम् अचोन्यनति इति सूत्रेण कृ धातु वृद्धि आगच्छति, इङ् परे वृद्धि भवति तो कार इति भवति। तो इदानीं भवति कुम्भयोग कार, कुम्भयोग अम् योगकार इति भवति। कृत्तदित समासा च इति सूत्रेण कृदन्त प्रातिपदिकं संज्ञा भवति इति पदस्य। तो कुम्भकार इति आगच्छति। कर्तृकर्मणो कृति इति यत् कुम्भकार इति प्रातिपदिकम् अस्ति, यत् गतिकारक उपपद संज्ञानां प्रातिपदिकस्य समस्तं पदं भवति। तो इति परिभाषायां कृते इति प्रातिपदिकं जब लभ्यते तत्र वयं समस्तपदं निर्माणं कुर्मः। तो इति यदि समस्तपदं भवति प्रातिपदिकमस्ति कुम्भकार, तो तदानीं कुम्भकार इति अनेन सुबत्पति सुप्रत्ययोजनेन सुयोजनेन कुम्भकार इति समस्तपदम् आगच्छति। तो यदि कुम्भकार समस्तपदं भवति तदानीं कर्तृकर्मणो कृति, वयं जानीमः कर्तृकर्मणो कृति इति सूत्रेण अनुक्तकर्मपदस्य कृत् योगे षष्ठी विभक्ति भवति। तो इदानीं कृत् कुम्भयोग अम् अस्ति, तो अम् इत्यस्य स्थाने ङस् इति विधीयते। तो कुम्भयोग ङस् योग कार इति भवति। तो इति अस्ति कर्तृकर्मणो कृति अनेन शास्त्रीयरीत्या कुम्भकार इति यत् उपपदमतिङ् अनेन प्रातिपदिकम् आप्नुत्वा प्राप्नुय इदानीं तत्र ङस् इति षष्ठी विभक्ति अलौकिकविग्रहवाक्यं भवति। कुम्भ योग ङस् योगकार विग्रहवाक्यं। तदानीम् आगच्छति किमर्थं कुम्भम् इत्यस्य कुम्भस्य इति भवति षष्ठी भवति, किमर्थं? कर्तृकर्मणो इति अनुक्तकर्मपदस्य कृत् योगे षष्ठी विभक्ति भवति। अण् इति कृदन्तपदमस्ति, अण् इति उनादिप्रत्यय अनुक्तकर्मणः षष्ठी विभक्तिः भवति, यतोहि कार इति तु कृदन्तं वर्तते। अनन्तं कृदन्तम् इति कृत्वा कृद्योगे कुम्भ इति कर्मपदस्य षष्ठी विभक्तिः जायते। अतः कुम्भयोगः नस् इति षष्ठी विभक्तिप्रत्ययः आयाति तत्र, न तु द्वितीयविभक्तिप्रत्ययः। अम् इति नास्ति, परन्तु षष्ठी विभक्तिप्रत्ययः तत्र आयाति। अस्तु, समीचीनं भगिनि, धन्यवादः। इदानीं तत्र भगिनी अत्र संशयः अस्ति, किञ्चित् उपरि अधः गच्छतु। उपरि वाक्यम् एकं भवत्या लिखितमस्ति, तत्र मम संशयः। अत्र कुम्भकारः इति समस्तपदस्य शास्त्रीयप्रक्रिया अधो लिखिता भवति वा लिखितः भवति? मया उक्तं मम न जाने, परन्तु मम मनसि कुम्भकारः इत्यस्य लिङ्गं प्राप्नोति वा उत शास्त्रीयप्रक्रिया इत्यस्य लिङ्गं प्राप्नोति? मया आल्रेडि परिष्कृतं, मया आल्रेडि परिष्कृतं चेत् न भवत्याः लेखने दोषः इति मम इण्टेन्शन् नासीत्, मम डौट् अभवत्। न अहम् अवगच्छामि, नास्ति चिन्ता, अहम् अवगच्छामि। लेखनदोषः इति न वदामि, अहम् आदौ एव उक्तवती, अहं परिष्कारम् अपि कृतवती, अतः स्थापितवती तत्र। अत्र वाक्ये कुम्भकारः इति समस्तपदस्य शास्त्रीयप्रक्रिया मया अथवा अस्माभिः अधो लिखिता अस्ति, कर्ता नास्ति इति प्रश्नः अस्ति खलु भवत्याः?
कर्तुः प्रश्नः वा कर्तुः प्रश्नः खलु कर्मणि प्रयोगे तदेव मम संशयः लिखितः वा लिखितः इति इदानीं भवत्या परिष्कृतम् अस्माकम् अट्लीस्ट् मम ज्ञानं किञ्चित् किं डौट्फुल् एवमेव अत्र भवत्याः लेखने यदि भिन्नः भवति मम मनसि इतोपि न भवत्याः न भगिनी भवत्याः ज्ञानं न्यूनम् इति न भवत्याः ज्ञानं बहु सम्यक् एव अस्ति एतादृशदोषाः बहवः दोषाः भवितुम् अर्हन्ति यतोहि यदा लिखामि तदानीं तावत् न चिन्तयामि एवमेव लिखित्वा अहम् अग्रे गच्छामि परन्तु यदा वयं पठामः तदानीम् एतादृशप्रश्नाः सन्ति चेत् सम्यक् एव नास्ति चिन्ता तत्र क्लेशः नास्ति परन्तु यदा आरब्धं तदानीमेव मया दृष्टं तत्र लिखितः इति दत्तमस्ति इति कृत्वा मया परिष्कृतम् कर्मणि प्रयोगे स्पेशलि बहु वीक् अस्ति खलु अस्माकं ग्रिप् नास्ति चिन्ता इत्युक्ते अत्र कर्ता कः इति चेत् मया अस्माभिः करपत्रेण शास्त्रीयप्रक्रिया आदौ लिखिता अस्ति इति वक्तुं शक्यते करपत्रमेव कर्ता ओके समीचीनं तर्हि इदानीम् अग्रे गच्छामः किम् अरुणा भगिनी अग्रे पठति वा अस्ति वा अरुणा भगिनी नमस्ते भगिनी पठति वा अग्रे आं भगिनि कुम्भयोगः नस् योगः कार समाससंज्ञा भवति प्राक् कडारात् समासः इति सूत्रेण पुनः अत्र तत्पुरुषः इति सूत्रेण तत्पुरुषसंज्ञा अपि भवति कुम्भयोगनस्य कार समासस्य प्रातिपदिकसंज्ञा भवति कृत् तद्धितसमासश्च इति सूत्रेण कुम्भयोगनस्य कार इदानीं सुप्रत्यय लोपः भवति सुपो धातुप्रतिकयोः इत्यनेन कुम्भयोगनस् कार इत्यस्मिन् नस् लुक् कुम्भकार अत्र प्रथमानिर्दिष्टं समास उपसर्जनम् इति सूत्रेण प्रथमाविभक्त्या यत् निर्दिश्यते समासविधीयकसूत्रं तस्य उपसर्जनसंज्ञा भवति अत्र समास विधायकसूत्रम् अस्ति उपपदमति अस्मिन् सूत्रे उपपदम् इति पदं प्रथमाविभक्तौ अस्ति अतः तस्य उपसर्जनसंज्ञा भवति अधुना उपसर्जनं पूर्वम् इति सूत्रेण उपसर्जनसंज्ञकपदस्य पूर्वनिपातः भवति अत्र कुम्भ इति पदस्य उपसर्जनसंज्ञा भूत्वा पूर्वनिपातः भवति तावत् भगिनि तावत् ओके अत्र अलौकिकविग्रहकमस्ति कुम्भयोगनस्योकार प्रथमं समाससंज्ञा भवति प्राक् कडारात् समासः इति सूत्रेण तत्पुरुषसमास अपि भवति कुम्भयोगनस्कार समास प्रातिपदिकसंज्ञा कृत् समासाचूत्रेण प्रातिपदिकसंज्ञा भवति कुम्भयोगनस् योगकार इदानीं सुप्रत्ययलुक् पत्र कारा इति प्रत्ययलुक् भवति अभवत् सुप्रत्ययलुक् भवति सूत्रमस्ति सुपो धातु प्रातिपदिकयोः इत्यनेन लुक् नस् नस् अपि सुप्रत्ययनस् लुक् भवति तदनन्तरं प्रथमनिर्दिष्टपदं समास उपसर्जनम् इति सूत्रेण I think क्षमतां वदति कुम्भयोगकारः प्रथमानिर्दिष्टसमासोपसर्जनं कुम्भम् इति प्रथमा विभक्ति अस्ति प्रथमा विभक्ति अस्ति अतः
सज्जन भूत्वा कुम्भम् इति प्रथमविभक्तौ नास्ति, कुम्भम् इति तु द्वितीयविभक्तौ एव अस्ति, परन्तु अत्र सूत्रं केन सूत्रेण अत्र उपपदसमासः तु उपपदम् अतिङ् इति सूत्रेण विधीयते। कुम्भम् इति पदम् उपपदम् अस्ति, उपपदम् अतिङ् इति सूत्रे उपपदम् इति पदं प्रथमविभक्तौ अस्ति, अतः प्रथमानिर्दिष्टसमास उपसर्जनम् इत्यनेन उपपदसंज्ञकस्य पदस्य उपसर्जनसंज्ञा भवति। उपसर्जनसंज्ञा भवति। अतः कुम्भम् इति द्वितीयविभक्तिः अस्ति, तस्य प्रथमविभक्तिः जायते इति न। कुम्भम् इत्यस्य उपपदसंज्ञा भवति, तर्हि उपपदसंज्ञकं पदं पूर्वपदम्, उपपदम् अतिङ् इति सूत्रे। तर्हि उपपदम् अतिङ् इति सूत्रमेव समासविधायकसूत्रमस्ति अस्माकम्। अतः उपपदम् अतिङ् इति सूत्रे किं पदं प्रथमविभक्तौ अस्ति इति अस्माभिः द्रष्टव्यम्। उपपदसंज्ञकं पदं पूर्वपदं प्रथमविभक्तौ वर्तते उपपदम् अतिङ् कृता सह समस्यते, कृता इति तृतीयान्तं, तर्हि उपपदम् अतिङ् कृता सह समस्यते, तर्हि उपपदसंज्ञकं पदं प्रथमविभक्तौ अस्ति इति कृत्वा उपसर्जनं पूर्वम् इत्यनेन पूर्वनिपातः भवति इति एतावत् दृष्टम्। इदानीं कुम्भम् इति पदं किमर्थं द्वितीयविभक्तौ अस्ति इत्युक्ते तत्तु तत्र प्रत्ययविधानार्थं, कृत् प्रत्ययविधानार्थं कर्मणि अण् इति सूत्रेण कर्मणि उपपदे धातुतः अण् प्रत्ययः विधीयते। कुम्भ इति कुम्भ इति उपपदसंज्ञकम् अस्ति, तर्हि उपपदसंज्ञकस्य पूर्वनिपातः। ओके, अस्तु, समीचीनं वा? आम्। अस्तु, तर्हि इदानीम् अन्तिमबिन्दुः, यः बिन्दुः अस्ति तत्र किम् उमा भगिनी पठति वा? कुम्भयोगः कार इदानीं लिङ्गस्य वचनस्य च निर्णयः भवति। परवलिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन उत्तरपदस्य लिङ्गं द्वन्द्वतत्पुरुषयोः विधीयते। उत्तरपदम् अस्ति कार इति, तस्य लिङ्गं पुल्लिङ्गं विवक्षितम्, अतः कुम्भकार इति समस्तपदस्य लिङ्गं भवति। पुल्लिङ्गं कुम्भकार योगः शु कुम्भकारः इति, अतः कुम्भकार इति समस्तपदस्य लिङ्गं भवति पुल्लिङ्गं, कुम्भकार योगः शु कुम्भकारः इति समस्तपदं प्रथम विभक्तौ एकवचनम्। अत्र कुम्भयोगः कार, अत्र लिङ्गं पुल्लिङ्गं, परवलिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन उत्तरपदस्य लिङ्गं समस्तपदस्य लिङ्गं भवति। उत्तरपदम् अस्ति कार इति, तस्य लिङ्गं पुल्लिङ्गं विवक्षितम्, अतः कुम्भकार इति समस्तपदस्य लिङ्गं भवति पुल्लिङ्गं कुम्भकार योगः सु कुम्भकारः, प्रथम एकवचनम् इति समस्तपदं प्रथम विभक्तौ एकवचनम्। समीचीनं भगिनि। तर्हि उपपदसमासः इति अपि तत्पुरुषः इति अधिकारे एव वर्तते, अतः परवलिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेनैव लिङ्गनिर्णयः। अत्र परवलिङ्गं द्वन्द्वतत्पुरुषयोः, द्वन्द्वसमासस्य तत्पुरुषसमासस्य परस्य यद् लिङ्गं तदेव लिङ्गं भवति समस्तपदस्य, तर्हि उपपदसमासः अपि तथैव, उपपदसमासः अपि तत्पुरुषसमासः तस्मिन् अधिकारे वर्तते इति कृत्वा, अतः अत्रापि
उत्तरपदस्य यद्लिङ्गं तद्लिङ्गमेव भवति। ओके, तर्हि प्रक्रिया सरला एव। कोऽपि संशयः अस्ति वा अत्र? अस्तु, तर्हि अग्रे गच्छामः। एवमेव इति किम् अनिमा भगिनी पठति वा? नमस्ते भगिनी, अत्र एकः संशयः। तत्र कुम्भकारी इति भवति। ममापि तदेव, कुम्भकारी इति भवति खलु स्त्रीलिङ्गे? आमां सत्यं, कुम्भकारी एव भवति। तर्हि कारी प्रथमं भवति किम्? न न न, कारी प्रथमं न भवति, कार एव भवति। तदनन्तरं यदा प्रातिपदिकम् अस्ति कार इति, तदानीं तत्र स्त्रीत्वविवक्षाय स्त्रीप्रत्ययं योजयित्वा स्त्रीत्वविवक्षायां स्त्रीप्रत्ययं योजयित्वा कुम्भकारी इति प्रातिपदिकम् इदानीं स्त्रीलिङ्गे अस्ति, तदानीं तस्मात् सुबुत्पत्तिः भवति। तत्तु परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः इति इत्यस्मात् पूर्वं भवति इति न। परवलिङ्गद्वन्द्वतत्पुरुषः इत्यनेन एव अस्माकम् अत्र तु विवक्षा अस्ति खलु, लिङ्गविवक्षा वा स्त्रीलिङ्गविवक्षा वा इति। तर्हि यतोहि कार इति शब्दस्य इदानीं निर्णयः न जातः लिङ्गं किम् इति, परन्तु लिङ्गविवक्षा अस्ति, अस्माकं विवक्षा अस्ति। पुल्लिङ्गे स्त्रीलिङ्गे यत्किमपि भवितुमर्हति, अतः विवक्षानुगुणम् इदानीं पुल्लिङ्गविवक्षा अस्ति चेत् कुम्भकार इति प्रातिपदिकं, तदानीं कुम्भकार इति प्रातिपदिकात् सुप्रत्ययः पुल्लिङ्गे विधीयते। तर्हि कार इति उत्तरपदस्य पुल्लिङ्गविवक्षा अस्ति इति कृत्वा कारः इति विवक्षा अस्ति इति कृत्वा उत्तरपदं कारः इति विवक्षा अस्ति इति कृत्वा समस्तपदस्य कुम्भकारः इति। यदि उत्तरपदम् अत्र कारी इति विवक्षा अस्ति, उत्तरपदस्य विवक्षा कारी इति विवक्षा वर्तते, तदानीं समस्तपदमपि स्त्रीलिङ्गे भवति कुम्भकारी इति रूपेण। परन्तु कुम्भकार इति द स्टार्टिङ्ग् पायिण्ट् अस्ति, तस्मात् एव स्त्रीत्वविवक्षायां स्त्रीप्रत्ययं योजयित्वा कुम्भकारी इति प्रातिपदिकात् सुप्रत्ययस्य उत्पत्तिः। व्याघ्री इति विषये पठितवन्तः खलु? तथा एव भवति खलु? आमां, सर्वत्र एवमेव। अस्तु, अग्रे गच्छति वा भगिनि? अस्तु, एवमेव इति ततः आरभ्य किल? एवमेव सूत्रं करोति इति सूत्रकारः इति समस्तपदं निष्पन्नं भवति। अग्रे गच्छामि वा तस्य विवरणं? तस्य विवरणं किमपि न आवश्यकम्, अग्रे गच्छतु। अस्तु, अष्टाध्याय्यां तृतीयाध्याये द्वितीयपादे उपपदसम्बद्धसूत्राणि सन्ति। तेषाम् अध्ययनं विना उपपदमतिम् इति सूत्रस्य कार्यं सम्पूर्णतया अवगन्तुं न शक्यते। अग्रिमं सर्वम् एतत् उपपदसम्बद्धसूत्राणि भवति इति चिन्तयामि। प्रथमम् अस्ति अम्मै वा व्ययेन। नाम इदानीम् अग्रिमकरपत्रं प्रति गन्तव्यम्। ओ अस्तु अस्तु, ओके, उद्घाटयामि। मया प्रदर्श्यते। धातोः इत्यस्य अनन्तरम् उपपदसंज्ञाविधायकं सूत्रं वर्तते, तत्रोपपदं सप्तमीस्थम् इति। अस्मिन् तृतीयधात्वधिकारे यानि सूत्राणि पठितानि सन्ति, तेषु सूत्रेषु यानि पदानि सप्तम्यन्तानि सन्ति, तैः पदैः निर्दिष्टाः ये वाच्यार्थाः तेषां वाचकानां पदानाम् उपपदम् इति संज्ञा भवति। अत्र उपपदसंज्ञाविधायकं सूत्रमस्ति, तत्रोपपदं सप्तमीस्थम् इति। तस्मिन्
तृतीयधात्वधिकारे यानि सूत्राणि अस्माभिः पठितानि तेषु सप्तम्यन्तानि यानि सन्ति तैः पदैः निर्दिष्टाः यः वाच्यार्थः न इत्युक्ते घटम् इति पदार्थं न यद् वाच्यार्थमस्ति तेषां वाचकानां पदानाम् उपपदम् इति संज्ञा भवति इति। अग्रे पठामि। अग्रे अपि पठतु। उपपदसमासः कथं ज्ञातव्यः? यदा धातुभ्यः कश्चन प्रत्ययः कस्यचित् उपपदस्य कारणेनैव विधीयते तदा तेन उपपदेन सह जायमानः समासः उपपदसमासः इति उच्यते। यथा आतोऽनुपसर्गे कः इति सूत्रं ज्ञापयति यत् यदि अनुपसर्गे उपपदे सति आकारान्तधातुभ्यः क प्रत्ययः भवति इति। अस्मिन् प्रक्रमे तत्रोपपदं सप्तमीस्थम् इति सूत्रेण उपपदसंज्ञा विधीयते। कथम् अस्माभिः ज्ञायते तत्र उपपदसमासः भवति इति तत्र दत्तमस्ति। धातुः अस्ति तदनन्तरं कश्चन प्रत्ययः इति अस्ति तत् उपपदस्य कारणेन एव तस्य विधानं भवति तर्हि एव उपपदसमासः भवति इति ज्ञायते। उदाहरणार्थम् आतोऽनुपसर्गे कः इति सूत्रमस्ति तत्र अनुपसर्गे उपपदे सति इत्युक्ते यदा उपपदं भवति परन्तु तत् उपपदम् उपसर्गः न इति अस्ति चेत् एव आकारान्तधातुभ्यः क प्रत्ययः भवति। इत्युक्ते इदानीं कश्चन शब्दः अस्ति तदनन्तरं आकारान्तधातुः अस्ति चेत् तद् प्रथमं पदं यदि उपपदसंज्ञकम् अस्ति चेदेव आकारान्तधातुभ्यः क प्रत्ययः भवति। इदानीं तद् प्रथमं शब्दं यदस्ति तद् उपपदसंज्ञकम् अस्ति अतः प्रथमः शब्दः यः अस्ति प्रथमं शब्दम् अस्ति इति न प्रथमः शब्दः। धन्यवादः भगिनि। प्रथमः शब्दः यदस्ति तत् उपपदसंज्ञकम् अस्ति इति ज्ञायते इति एव अत्र दत्तमस्ति। प्रथमः शब्दः यः अस्ति यदस्ति इति न यः अस्ति सर्वं नपुंसकलिङ्गे एव भवति। प्रथमः शब्दः यः अस्ति तत् उपपदसंज्ञकं भवति। सः उपपदसंज्ञकः भवति। सः उपपदसंज्ञकं भवति इति प्रादेशिकभाषायाः प्रभावः। सर्वत्र अम् इति अस्ति। तदर्थमेव वदामि। सम्यक् अस्तु तर्हि इदानीं किञ्चित् अग्रे गच्छामः। किं लक्ष्मी भगिनी पठति वा? धन्यवादः भगिनि। अहं पठामि। धातुतः विहितः खलु तदारभ्य खलु धातुतः विहितः प्रत्ययः तथा च तन्निमित्तभूता उपपदसंज्ञा इति उभे कार्ये युगपत् भवतः। एतादृशं कार्यं सन्नियोगशिष्ट इति उच्यते। सन्नियोगशिष्टस्य अर्थः अस्ति यौ सः आगच्छतः सहैव च गच्छतः। यतः क प्रत्ययस्य विधानस्य उपसर्गस्य उपपदसंज्ञा कृत्वा उपपदसंज्ञा कृता अतः इयम् उपपदसंज्ञा प्रत्ययविधिना सह सन्नियोगशिष्टा अस्ति। तस्मात् क प्रत्ययेन सहैव उपपदमतिङ् सूत्रेण अस्य उपपदस्य क प्रत्ययान्तकृतन्तेन यथा प्रायोगदायोगक प्रदा अगिवर् प्रायोगधायोगक प्रधा commonly refers to the
periphery or rim of a wheel. Prayogajna yogaka prajna, highly knowledgeable. Saha nitya samasah, प्रत्ययान्तकृदन्तेन सः नित्यसमासः प्रवर्तते. अत्र धातुतः विहितः प्रत्ययः तथा च तन्निमित्तभूता उपपदसंज्ञा इति उभे कार्ये युगपत् भवतः इति अत्र वाक्यमस्ति. इत्युक्ते उपपदसमासः तथा एव भवति यदा उपपदं सुबन्धेन सह कृदन्तः युज्यते. तर्हि अत्र कृदन्त इति धातुना विहितः प्रत्ययः अस्ति. सः तु सर्वदा उपपदसंज्ञया सः एव भवति इति अत्र उक्तमस्ति. तर्हि तदर्थम् एकं वाक्यम् उच्यते, सन्नियोगशिष्टा इति वाक्यमस्ति. अस्य अर्थः अस्ति यौ सः आगच्छतः सहैव गच्छतः इति. इत्युक्ते केन सह आयाति तेन सह एव तिष्ठति. यदि येन सह आगतः तत् गच्छति चेत् यत् आगतं तदपि गच्छति इति अर्थः स्यात् इति मन्ये. अतः अत्र कप् प्रत्ययस्य विधानम् उपसर्गस्य उपपदसंज्ञा कृता का इति प्रत्ययः यतः का प्रत्ययस्य विधानाय उपसर्गस्य उपपदसंज्ञा कृता. अत्र उपसर्गः कः इति प्रा इति उपसर्गः. उदाहरणं स्वीकुर्मः चेत् प्रा इति उपसर्गस्य उपपदसंज्ञा कृता अस्ति. ततः परं धा इति धातुतः कप् प्रत्ययस्य विधानमपि जाता. उपपदसंज्ञा प्रत्ययविधिना सह संयोगशिष्टा अस्ति इति उच्यते इदानीं. तर्हि अत्र प्रा योग दा योग का इति उदाहरणं स्वीकुर्मः चेत् क इति प्रत्ययः अस्ति, दा इति धातुः अस्ति, प्रा इति उपसर्गः. इदानीम् उपपदसंज्ञा प्राप्यते. केन सूत्रेण इति न जाने. तर्हि अत्र कप् प्रत्ययस्य विधानं केन सूत्रेण उपपदसंज्ञा जायते इति न जाने इति न. तत्र उक्तं सप्तमीस्थम् एकमेव सूत्रं अस्तु अस्तु. तर्हि प्रा इति उपसर्गस्य उपपदसंज्ञा विधीयते. ततः परं दा इति धातुतः कप् प्रत्ययः विधीयते. तर्हि अत्र क प्रत्ययेन सह एव उपपदम् अतिङ्सूत्रेण अस्य उपपदस्य क प्रत्ययान्तकृदन्तेन सह नित्यसमासः प्रवर्तते इति अत्र उक्तम्. इत्युक्ते अत्र प्रा इति उपपदसंज्ञा अस्ति इति कारणात् दा धातुतः कप् प्रत्ययः विधीयते. तर्हि प्रा इत्यस्य उपपदसंज्ञा नास्ति चेत् दा इत्यस्य कप् प्रत्ययः अपि न विधीयते इति अर्थः स्यात्. तर्हि अत्र सन्नियोगशिष्टा इति उक्तत्वात् अत्र नित्यसमासः एव भवति इति अत्र उच्यते इति मम अवगमनम्. सम्यक् भगिनि. अत्र एकः एव प्रश्नः अस्ति. प्रद इति पदं दृष्ट्वा सामान्यतया वयं किं चिन्तयामः? इदं तु गतिसमासः अथवा प्रादिसमासः इत्येव चिन्तयामः खलु. प्रादिसमासः न गतिसमासः इति चिन्तयामः. यतोहि प्र इत्यस्य धातुना योगे गतिसंज्ञा भवति. अतः प्रद इति गतिसमासः इति वयं चिन्तयामः. परन्तु ततोपि इतोपि वयं चिन्तनं कुर्मः चेत् वस्तुतः अत्र क प्रत्ययः उपपद किं क प्रत्ययः एकेन सूत्रेण विधीयते. तत् सूत्रं तु उपपदसंज्ञायाः अधिकारे वर्तते. अतः अत्र गतिसमासम् अपि प्रबाद्य उपपदसमासः एव जायते. प्रद इति उपपदसमासः, प्रज्ञा इति उपपदसमासः. प्र इति उपपदं
उपपदसंज्ञा कथं प्राप्नोति भगिनी? प्र इति कथम् उपपदसंज्ञा इत्युक्ते अत्र सूत्रमस्ति खलु आतोनुपसर्गे कः अनुपसर्गेभ्यः धातुभ्यः ओके ओके ज्ञापयति यदि अनुपसर्गे उपदेशति अनुपसर्गे इति उक्तं वा अथवा मम मुद्रणदोषः अस्ति वा मुद्रणदोषः अस्ति वा इति पश्यतु उपसर्गे वा अनुपसर्गे वा सम्यक् अस्ति भवत्याः प्रश्नः अनुपसर्गे इति एव सूत्रे अस्ति अनुपसर्गेभ्यः परन्तु अत्र अनेन सूत्रेण न अत्र तु भिन्नं सूत्रमस्ति इति चिन्तयामि भगिनि प्रदः इत्युक्ते अत्र प्रदः इति तत्र शः स्यात् सूत्रेण अस्ति इत्युक्ते धा धा विभाषा श प्रत्ययः भवति ददाति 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 ददात्योः विभाषा तत्र भिन्नं सूत्रमस्ति भगिनी प्रेदाज्ञः इति प्रेदाज्ञः इत्यनेन किं सूत्रसङ्ख्या का न तदन्यमस्ति न तद् नास्ति अत्र तु अत्र अनेन सूत्रेण नास्ति भगिनि आतोनुपसर्गे कः इत्यनेन नास्ति परन्तु प्रदः इति तु भिन्नसूत्रेण भवति ओके अत्र केन सूत्रेण भवति इति वयं पश्यामः अनन्तरं तत्र आतोनुपसर्गे कः इत्यनेन न भवति इति प्रायः भगिनी आतश्चोपसर्गे अकारान्तेभ्यः अनुपसर्गेभ्यः कर्मणि उपपदे कप्रत्ययः भवति आतश्च उपसर्गे इति सूत्रम् 136 31 ओके ओके आतश्चोपसर्गे अत्र आतोनुपसर्गे इति नास्ति आतश्चोपसर्गे मम दोषः तत्र आतश्चो सम्यक् भगिनी धन्यवादः भगिनी आतश्चोपसर्गे इति लेखनीयम् आसीत् आतोनुपसर्गे इति दोषेण उक्तवती तत्र समीचीनं परिष्करोमि तत्र अतः अनुपसर्गे उपपदे इति न उपसर्गे उपपदे इति भवेत् इत्युक्ते समान नामकरणं समानरीत्या सूत्रद्वयं वर्तते आतश्चोपसर्गे इति अत्र एकमेव वक्तव्यम् अस्मिन् सूत्रे अत्र सन्नियोगशिष्टः इति यदा वयं वदामः सन्नियोगशिष्टानां सह वा प्रवृत्तिः सह वा निवृत्तिः संयोगशिष्टानां सह एव प्रवृत्तिः सह एव निवृत्तिः ते सह एव आगच्छतः सह एव गच्छतः अत्र उपपदसंज्ञा वर्तते चेदेव प्रत्ययस्य विधानम् उपपदसंज्ञा नास्ति चेत् प्रत्ययस्य विधानमपि न भवति ओके परन्तु भगिनी
आकारान्तेभ्यः धातुभ्यः उपसर्ग उपपदे कप् प्रत्ययः भवति इति अस्ति। हा, उपसर्ग उपपदं वा प्रकर्षेण इति अस्ति, प्रकर्षेण जानाति। आम्, प्र इति उपसर्गः एव खलु, प्र इति उपसर्गः एव खलु। न, परन्तु तद् उपपदसमासः वा? आमां, प्रदः इति उपपदसमासः। एवं वा? तस्मिन्नेव अधिकारे अस्ति खलु। आतश्च उपसर्गे 3 to 136 इति उक्तवती खलु। 3 उपसर्गे इत्यत्र उपसर्गे इति पदं सप्तमी विभक्तौ अस्ति इति कारणात् एव अत्र उपपदसंज्ञा। अस्तु अस्तु अस्तु, धन्यवादः भगिनि। ओके, हा, अधुना सूत्रम् मया समीकृतम्। आतश्च उपसर्गे इति सूत्रेण अकारान्तेभ्यः धातुभ्यः उपसर्गे उपपदे कप् प्रत्ययः भवति। ओके, तर्हि अत्र आतः 3 to 3 अपि च 3-1-136 क्लाश् भवति खलु। किं 3-1-136 and 3 to 3 भवत्या अत्र यत् टङ्कनं क्लाश् न भवति। तत्र तु अनुपसर्गे इति अस्ति खलु, अत्र तु उपसर्गे इति अस्ति। अनुपसर्गे उपपदे अपि च उपसर्गे उपपदे भेदः अस्ति खलु। अस्तु, आतः अनुपसर्गे कः भवति, आतः उपसर्गः भवति चेत् अपि कः भवति, एवं वा? आमाम् आमाम्, अत्र आतोनुपसर्गे इत्यत्र कर्मणि उपपदे इत्यपि अस्ति। तत्र कर्मणि उपपदे आकारान्तेभ्यः अनुपसर्गेभ्यः कर्मणि उपपदे कप् प्रत्ययः भवति। एवम्, अत्र कर्मणि उपपदे इति नास्ति। किम्, समीचीनं वा? अत्र यद् लिखितमस्ति तत् समीचीनमेव खलु, दोषः नास्ति इति मन्ये। अत्र उपपदसमासस्य उदाहरणानि एव, सूत्रमेव तत् मुद्रणदोषः किं यत्किमपि टङ्कणदोषः। यतोहि अष्टाध्याय्यां मध्ये यद् एकवाक्येन काशिकायां लिखितः भवति खलु, एकवाक्येन लिखितं भवति, तद् कापि पेस्ट् यदा करोमि तदानीं मया दोषेण अन्यत् सूत्रं स्वीकृतवती। ओके, किमपि भवति। तर्हि इदानीम् अत्र स्पष्टमस्ति खलु, आतश्च उपसर्गे इत्यत्र कथं सूत्रमस्ति इति चेत्, उपसर्गे उपपदे उपसर्गः उपपदरूपेण विद्यते चेत् आकारान्तेभ्यः धातुभ्यः कप् प्रत्ययः भवति। तर्हि प्र इति उपसर्गः वर्तते। अत्र सर्वत्र यानि उदाहरणानि दत्तानि सर्वत्र आकारान्तदातवः, डा इति धातुः, धा इति धातुः, ज्ञा इति धातुः आकारान्तदातुः। तस्मात् कप् प्रत्ययः भवति। प्रदः प्रदः प्रज्ञः इति तत्र रूपाणि। अस्तु, तर्हि इदानीम् अग्रे गच्छामः। तत्र किम् आं भगिनि, अस्मिन् उपपदम् अतिङ् सूत्रे सुप् सुपा इत्यस्य अधिकारस्य अनुवृत्तेः कारणात् गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति परिभाषाबलेन सुबुत्पत्तेः पूर्वमेव प्रातिपदिक अवस्थायाम् अयं समासः जायते। लिङ्गबोधकप्रत्ययाः स्त्रीप्रत्ययाः सुप् प्रत्ययाः च तदनन्तरं विधीयन्ते।
पूर्वं यद् चर्चितं तदेव खलु भगिनी उपपदम् अतिङ् इति सूत्रे सुप् सुपा इत्यस्य किम् अनुवृत्तिः न युज्यते इति न युज्यते गतिकारक उपपदानां कृद्भिः सह समासवचनं प्राक् सुप् उत्पत्तेः इति परिभाषाबलेन पूर्वमेव यदा प्रातिपदिक अवस्थायाम् अस्ति तदा एव उत्तरपदं किं सुबन्तं पूर्वपदं सुबन्तम् उत्तरपदं प्रातिपदिकं भवति तदा एव सुबन्तम् इति अपि नास्ति उपपद सुबन्तं भवति चेत् तदा प्रातिपदिकेन सह समासः भवति परिभाषाबलेन गतिकारक उपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति परिभाषाबलेन अपि च लिङ्गस्य प्रातिपदिकसंज्ञा यदा समासः भवति तदनन्तरं अस्माकं विवक्षा अनुगुणं लिङ्गं भवति तदनन्तरं सुप् प्रत्यय युज्यते तदा सुबन्तं भवति समस्तपदं सुबन्तं भवति सम्यक् वा भगिनि समीचीनम् अग्रे यथा प्रयोगः दा योगः क इत्यस्य आतो लोप इति च इति सूत्रेण आकारलोपे कृते प्रद इति प्रातिपदिकं सिद्ध्यति एवमेव प्रयोगः ज्ञा योगः क प्रज्ञा इति प्रातिपदिकं सिद्ध्यति प्रयोगः धा योगः क प्रध इत्यादि अत्र क प्रत्ययः उपसर्गस्य उपपदसंज्ञा च सहैव भवतः अयं समासश्च नित्यः अत्र आकारान्त धातु भवेत् अपि च प्र इति उपसर्ग किम् उपपदसंज्ञक उपसर्गः अस्ति खलु भगिनी प्र इति उपपदसंज्ञक उपसर्गः आम् उपपदसंज्ञक उपसर्गः तदा आतो लोप इति च इति सूत्रेण आकारान्त किं धातोः आकारः लुप्यते अतः प्रद इति प्रातिपदिकं सिद्ध्यति एवमेव प्रज्ञा इत्यत्र प्रज्ञा इति प्रातिपदिकं प्रयोगः इति प्रातिपदिकं नास्ति प्रज्ञः इति सुबन्तं प्रज्ञा अन्ततो गत्वा प्रज्ञः प्रदः अपि च प्रथः इति सुबन्तं समस्तपदम् अत्र क इति प्रत्ययः उपसर्ग उपपदसंज्ञकेन सह एव भवति यदि उपपदसंज्ञकः उपसर्गः न भवति तदा क प्रत्ययः अपि न विधीयते अतः एषः समासः अपि नित्यसमासः अग्रे पठामि वा भगिनि एवमेव एवमेव किम् अस्ति सूत्रे किमस्ति आतो लोप इति च तो इदागम अपि अस्ति वा न आतो लोप इति च इति सूत्रं किं वदति अस्माभिः अन्यत्र कुत्रचित् स्थापितमासीत् आतो लोप इति च इत्यनेन आकारस्य
किम् इति परे अजादौ आर्धधातुके इति इति अजादौ आर्धधातुके इति च आकारान्तस्य अङ्गस्य आकारस्य लोपः अजादि आर्धधातुके क इति अ इति अवशिष्यते खलु अ इति अवशिष्यते प्रदायोगः अ दा इति आकारान्तः अस्ति आकारस्य लोपः भवति अ इति अजादिः अस्ति आर्धधातुकः अस्ति कित् अपि अस्ति इति कृत्वा अथ लोप इति च इत्यनेन आकारस्य लोपः अजादि आर्धधातुके क्निति क अस्ति इति कृत्वा किमिति आम् अस्तु क सत्यं किनिति प्रत्यय एवमेव उपसर्गे रुवः इति सूत्रेण उपसर्गस्य उपपदत्वे सति रु धातोः घञ् प्रत्यये संरावः the loud chatter or shouting of a large crowd or the collective chirping crying of birds and animals in a forest when startled uparavaha secondary sound a lesser noise or a sound made nearby पूर्वं किम् आसीत् संरावः उपरावः अस्तु संरावः उपरावः इति रूपद्वयं सिद्ध्यति वौ क्षु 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 श्रुवः इति सूत्रेण विक्ष्वः विश्रावः अवोदोर्निः इति सूत्रेण अवनयः bringing down lowering or humbleness unnayah lifting up raising elevation or inference tatha cha pre drushruvah iti sutrena pradravah flight running away or escaping prastavah introduction proposal ityadini upapada samasasya udaharanani ज्ञेयानि एकस्य एकस्य शब्दस्य कृते सूत्रं रचितम् एतत् खलु भगिनि एकस्य शब्दस्य अथवा शब्दद्वयस्य कृते सूत्रं रचितं तस्य विशेषः अर्थः उपपदसमासः अपि अस्ति तत्र विश्रावः इति समासः उपसर्गे रुवः इति सूत्रेण रु इति धातु अस्ति तत्र घञ् प्रत्यये सम् इति उपसर्गः रु धातुतः घञ् प्रत्ययः भवति तदा रावः इति भवति वा रुवः रावः इति भवति अपि च उपरावः इत्यपि सिद्ध्यति उपसर्गे रुवः समुपसर्गपूर्वकः रु धातुतः समुपसर्गपूर्वकः रु धातुतः क प्रत्ययः यदा भवति अ इति अवशिष्यते रु इत्यत्र गै प्रत्ययः क प्रत्ययः न गै प्रत्ययः उपसर्गः सम् इति उपसर्गः रु इति धातुः घञ् इति प्रत्ययः घञ् प्रत्ययः नित् अस्ति अतः इत् अस्ति इति कृत्वा किमस्ति अचोयनिति इत्यनेन वृद्धिः रु इत्यस्य रौ इति भवति संयोगः रौ देन् यचोयवायवः राव् राव् योगः घञ् इत्यत्र अ इति अवशिष्यते अतः संरावः एवमेव उपरावः अत्र उपसर्गे अस्ति अतः उपसर्गसम्यक् उपपदसंज्ञा भवति एवमेव रूपद्वयं सिद्ध्यति वौ क्षु श्रुवः इति सूत्रेण अत्र वौ इति
न वौ इति तु सप्तमी नास्ति क्षु श्रुवः वौ इति सप्तमी एव अस्ति कथं वि इति अस्ति चेत् ओ हरौ मतिः मतौ मतौ अस्तु अस्तु अतः वौ क्षु श्रुवः इति सूत्रेण विक्ष्वः इति सिद्ध्यति वि इति उपसर्गेण सह क्षु धातु अत्रापि घञ् प्रत्ययः वा भगिनि अत्र घञ् प्रत्यय अत्र भगिनी अत्र यानि सूत्राणि सन्ति तत् क्रमेण वयं पश्यामः तदानीम् अत्र चिन्तनं कुर्मः भगिनि रूपस्य विषये यतोहि एकैकं सूत्रं वयम् अग्रे पश्यामः टेबल् अस्ति अग्रे तत्र वयं क्रमेण वयं पश्यामः अत्र एवमेव लिखितम् अस्तु एवमेव विश्रावः अपि च अवनयः इति सूत्रेण अव इति न अवोदोर्निः इति सूत्रेण अवनयः इति सिद्ध्यति उन्नयः उत् इति किम् उपसर्गः उपपद उपसर्गः एवमेव प्रे द्रु श्रुवः इति सूत्रेण प्रद्रावः प्रस्तावः इति सिद्ध्यन्ति सिद्ध्यतः भिक्षवः इत्युक्ते विदिन् द कम्युनिटि भिक्षवः इत्युक्ते कम्युनिटि इत्यर्थः कम्युनिटि विश्रावः इत्युक्ते इत्युक्ते ग्लोरि इति अर्थः विश्रावः इति तु एको इत्यपि भवितुमर्हति विश्रावः ओके अस्तु इदानीम् अत्र साक्षात् किञ्चित् पठित्वा टेबल् मध्ये गच्छामः अन्तिमवाक्यं पठामि वा भगिनि ओ अस्तु लक्ष्मी भगिनी पठति अहं भगिनि आमाम् अन्तिमः विशेषः ध्यानं देयं यत् एतेषु समासेषु ये प्र सम वि अव उत् इत्यादयः प्रादयः दृश्यन्ते ते अधुना न गतिसप्तकाः न वा उपसर्गसप्तकाः अपि तु ते उपपदसप्तकाः सन्ति अतः प्रादीनाम् इयम् उपपदसंज्ञा गति उपसर्गसंज्ञा बाधित्वा प्रवर्तते यदा भगिन्या संज्ञाः बाधित्वा प्रवर्तते संज्ञाः बाधित्वा गति उपसर्गसंज्ञाः बाधित्वा द्वितीया बाधित्वा प्रवर्तते भगिन्या पूर्वमेव उक्तं यत् यदा पूर्वं शृण्मः प्रा इति अत्र किं प्रादयः इति भाति गतिसंज्ञकः वा उपसर्ग गतिसंज्ञकः वा इति भासते किन्तु तथा न स्वीकर्तव्यम् अपि तु ये सर्वे इत्युक्ते प्रा सम वि अव उत् इत्यादयः उपपदसंज्ञकाः सन्ति अतः प्रादीनाम् इयं ये शब्दाः प्रा इति आरभ्य प्र सम वि अव उत् इत्येते उपपदसंज्ञकाः गति उपसर्गसंज्ञा बाधित्वा ये प्रवर्तन्ते गतिसंज्ञकाः अपि नास्ति उपसर्गकाः अपि नास्ति किन्तु उपपदसंज्ञकाः वर्तन्ते इति अत्र विशिष्टः बिन्दुः अग्रे गच्छतु भगिनि अग्रे गच्छतु तृतीयाध्याये येषु सूत्रेषु उपपदसंज्ञाम् आधारीकृत्य धातुतः कृत् प्रत्ययाः विधीयन्ते तेषां सङ्ग्रहः अत्र दीयते
अस्माभिः पठितं यत् तृतीय अध्याये धातोः इति अधिकारपरिधौ यानि सूत्राणि सप्तमी विभक्तौ विधीयन्ते तेषाम् उपपदसंज्ञा भवति इति। तर्हि अत्र तेषां सङ्ग्रहणं कृत्वा अत्र आवल्यां तानि सूत्राणि दत्तानि। पठामि किं प्रथमं सूत्रं स्वीकरोतु। वदः सुपि क्यप् च, वदः सुपि क्यप् च। तृतीयाध्याये प्रथमपादे षष्टाधिक-एकशततमं सूत्रं। सूत्रार्थः अस्ति अनुपसर्ग इति वर्तते वदेर्धातोः सुबन्ते उपपदे अनुपसर्गे क्यप् प्रत्ययः भवति चकारात् यच्च। सूत्रे विद्यमानस्य च शब्दस्य प्रभावेण क्यप् प्रत्ययेन सह यत् प्रत्ययः अपि विकल्पेन भवति। ब्रह्मोद्यम, ब्रह्मवद्यम, the speaking, reciting or discussing of Brahman. Satyodhyam, Satyavadyam, the speaking of the truth. धातुः वद इति अस्ति, प्रत्ययः क्यप् अथवा यत् अस्ति। अग्रे अन्तिम आवली न दृश्यते, विशेषः इति किमपि उक्तमस्ति अत्र। अत्र सूत्रमस्ति वदः सुपि क्यप् च इति सूत्रमस्ति। वद् धातोः कृते अस्ति। अनुपसर्ग इति वर्तते वद् धातोः सुबन्धे उपपदे अनुपसर्गे क्यप् इति प्रत्ययः विधीयते। तर्हि अत्र सप्तमेन्दं पदं सूत्रे तु सुपि इति एव अस्ति। प्रायः अनुवृत्तिसहितसूत्रे सुबन्ते उपपदे अनुपसर्गे इति अपि दत्तं। तर्हि तेषां परतः इति अर्थः वद् धातोः क्यप् इति प्रत्ययः विधीयते। क्यप् वद् इत्यस्य अनन्तरं क्यप् विधीयते इति। तर्हि अत्र सुबन्ते अनुपपदे सुबन्ते उपपदे अनुपसर्गे इति तु इदानीम् उपपदसंज्ञा तेषां भवति इति भावयामि। अत्र विशेषः इत्यत्र तु उपपदे सुपि अनुपसर्गे। आम् आम्। तर्हि विशेषः इत्युक्ते अत्र उपपदसंज्ञकाः भवन्ति उपपदे सुपि अनुपसर्गे। उपपदे इति किमस्ति इत्युक्ते सुप् एव उपपदमस्ति, सुप् एव उपपदमस्ति, सुप् उपसर्गः नास्ति, उपसर्गभिन्नः अस्ति, उपपदं वर्तते। ओके। अनुपसर्गः सुप् उपपदसंज्ञकः यदा भवति इति अर्थः। सुप् प्रत्ययः यदा उपसर्गः न भवति, यदा उपपदसंज्ञे सति इति अर्थः, तदा वद् धातोः अनन्तरं क्यप् अथवा यत् प्रत्ययः विधीयते इति अर्थः। समीचीनं वा? आमाम्। उदाहरणमपि दत्तमत्र। उपपदे सुपि, उपपदे सुपि, सुप् एव उपपदं, सुबन्धम् उपपदं, परन्तु सुबन्तपदम् उपसर्गः नास्ति। उपसर्गभिन्नं सुबन्तं पदम् उपपदरूपेण विद्यते चेत् वद् धातुतः क्यप् प्रत्ययः अथवा यत् प्रत्ययः विकल्पेन भवति। यथा ब्रह्म प्लस् वद् धातुः प्लस् क्यप्, तत्र ब्रह्म प्लस् वद् तत्र सम्प्रसारणं भूत्वा अत्र प्रक्रिया अधिकं वयं न चिन्तयामः भगिनि। इच्छामः चेत् स्वतः साधयामः, परन्तु सम्प्रसारणं भवति वद् धातोः, अतः वद् इति उद् इति भवति। ब्रह्म प्लस् बुद्ध्यं, यत् प्रत्ययः भवति चेत् बुद्ध्यं, न यत् प्रत्ययः भवति चेत् न क्यप् प्रत्ययः भवति चेत् ब्रह्म प्लस् उद्यं ब्रह्मोद्यं, यत् प्रत्ययः भवति चेत् वद्यं ब्रह्मवद्यं। ब्रह्म प्लस् वद् प्लस् यत्
ब्रह्मवद्यम् एवमेव सत्योद्यं सत्यवद्यम् किन्तु अत्र सूत्रे एव उपपदे इति उक्तं खलु अत्र सूत्रं किम् अस्ति एकवारं पदः सुपि क्यप् च इत्युक्ते अत्र अनुवृत्तिसहितसूत्रं सर्वं मया न दत्तम् इत्युक्ते तत्र बहूनि सूत्राणि सन्ति अतः सर्वं दातव्यं चेत् बहु समयः अपेक्षितः अस्ति यतोहि अस्माकं कृदन्तप्रकरणम् अध्ययनं नास्ति इति कृत्वा सरलरीत्या सूत्रार्थः कः इति मया तत् दत्तं कुतः उपपदम् इति आयाति इति चेत् तत्र अनुवृत्तिः भवेत् अनुपसर्गे इति अनुवृत्तिः भवेत् अनुपसर्गे इति अनुवृत्तिः भवति चेत् अनुपसर्गः एव उपपदम् अतः उपसर्गभिन्नं पदम् उपपद इति अपि अत्र अनुवृत्तिः अस्ति वा अथवा न उपपदम् इति अनुवृत्तिः नास्ति अनुपसर्गे इति पदं पदस्य एव उपपदसंज्ञा भवति इति अत्र उच्यते समीचीनं तत्तु तत्रोपदं सप्तमीस्थम् इत्यनेन अनुपसर्गे इति पदस्य उपपदसंज्ञा भवति अवगतवती अतः भगिनी अत्र आवश्यकता अपि भवति वा सारी सुप् इत्यस्य एव उपपदसंज्ञा खलु आम् अतः वदे धातोः इति वदेः इति वद् धातोः वा वदे आमां वदेः धातोः इत्युक्ते वद् धातोः काशिकायाम् एवं लिखितमस्ति वदेः धातोः इति इत्युक्ते वद् इत्यस्य धातोः अस्तु अस्मिन् सूत्रे वदः सुपि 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 इति पदम् अस्ति खलु सुपि इति पदम् अत्र विशेष्यमस्ति तस्य विशेषणम् अस्ति अनुपसर्गे सुपि तर्हि अत्र वद इत्यस्मात् अनन्तरं भवति वा न पश्यन्तु सुपि इति सप्तम्यन्तं पदं तदेव उपपदसंज्ञकमस्ति सुपि इति उपपदसंज्ञकमस्ति तत्र अनुवृत्तिः भवति अनुपसर्गे इति तर्हि अनुपसर्गे इति सुपि इत्यस्य विशेषणम् अस्ति अनुपसर्गे सुपि उपपदे सति वद् धातुतः क्यप् प्रत्ययः भवति चकारेण यत् प्रत्ययः अपि भवति विकल्पेन किम् तर्हि सुप्रत्ययः कदा विधीयते कुत्र अस्ति सुप्रत्ययः सुपि इत्युक्ते सुबन्तम् इति वा सुपि इत्युक्ते सुबन्तम् उपपदे सति अनुपसर्गे सुबन्ते उपपदे सति तदेव काशिकायां लिखितमस्ति खलु एकक्षणम् अत्र पश्यतु अनुपसर्गे इति वर्तते इति अनुवर्तते वदेः धातोः सुबन्ते उपपदे अनुपसर्गे क्यप् प्रत्ययः भवति चकारात् यच्च स्पष्टतया लिखितमस्ति सुबन्ते उपपदे सुप्रत्ययः भवति इति नास्ति अत्र अर्थः सुपि इति सप्तम्यन्तम् अस्ति अतः उपपदसंज्ञकम् इति अर्थः प्रत्यग्रहणे तदन्तग्राह्याः सुप् इत्यनेन सुबन्तम् इति अर्थः तर्हि इदानीं सुबन्तम् अत्र कः वद् धातुः अनन्तरं ब्रह्म इति सुबन्ते ब्रह्म इति सुबन्ते उपपदे सति अनुपसर्गे उपसर्गः नास्ति ब्रह्म इति सुबन्तं पदं तद् उपपदरूपेण विद्यते चेत् वद् धातुतः किमस्ति क्यप् प्रत्ययः अथवा यत् प्रत्ययः भवति क्यप् प्रत्ययः भवति चेत् ब्रह्मोद्यं यत् प्रत्ययः भवति चेत् ब्रह्मवद्यं ब्रह्म इति पदमेव परसप्तमी इति स्वीकृतवती तदा भ्रमः जातः सप्तमी परसप्तमी पश्यतु नास्ति न अत्र सुप् प्रत्ययस्य विधानं नास्ति सुप् प्रत्ययस्य विधानं तृतीय अध्याये कुत्रापि नास्ति अतः सुप् प्रत्ययस्य विधानम् इति चिन्तनम् असमीचीनं चिन्तनं सुप् प्रत्ययस्य विधानं नास्ति सुप् प्रत्यये परे इति अपि नास्ति अत्र सुपि इति तत्र उदं सप्तमी स्तम् इत्यनेन उपपदसंज्ञकम् अस्ति अन्यत्र
परसप्तमी इति वयं चिन्तयितुं शक्नुमः, परन्तु अत्र तु तत्रोपदं सप्तमीस्थम् इति अधिकारे वर्तते, अतः उपपदसप्तमी अस्ति वा नास्ति वा इति प्रथमतया चिन्तनीयम्। उपपदसंज्ञकं वर्तते चेत् तदानीं परसप्तमी अथवा किमपि नास्ति। एवं न वक्तुं शक्नुमः वद् धातुतः क प्रत्ययः भवति सुपि प्रत्यये परे इति वदति चेत् सूत्रं कुत्रापि कार्यं न करोति। यदि वदति परसप्तमी न तदेव भगिनी सुपि इति सुबन्ते इति कथं वा वयम् अवगच्छामः? न एकक्षणम् अहं भगिन्याः संशयं निवारयित्वा भवत्याः प्रश्नं प्रत्यागच्छामि। भगिनी सुपि इति परसप्तमी कदापि न भवति। किमर्थमिति चेत् वद् धातुतः यप् प्रत्ययः भवति यदा सुपि प्रत्यये परे इति चेत् कदापि न भवति, इदं सूत्रं व्यर्थं भवति। सुपि प्रत्यये परे वद् धातुतः यप् प्रत्ययः भवति इति कदापि वक्तुं न शक्नुमः। प्रथमं प्रातिपदिकनिर्माणं भवति, तदनन्तरमेव सुबुत्पत्तिः भवति। अतः सुप्रत्ययस्य प्रत्ययः परः वर्तते तदानीमेव प्रत्ययविधानं भवति इति नास्ति, अतः तत् नास्ति। इदानीं सुपि इत्यनेन सुबन्ते उपपदे इत्युक्ते प्रत्यग्रहणेन तदन्तग्राह्यः इति अस्ति खलु परिभाषा, अतः सुपि इत्यनेन सुबन्ते उपपदे इति अर्थः। सुपि इति सप्तम्यन्तं वर्तते, अतः सुपि इत्यनेन सुबन्ते उपपदे सति वद् धातुतः क्यप् प्रत्ययः अथवा यत् प्रत्ययः भवति। अस्तु, आं भगिनि, स्पष्टता अस्ति खलु? आम्। अस्तु, कोऽपि वदतु सूत्रार्थः कः इति। अत्र किं सरला भगिनी वदतु। वद सुपि क्यप् च वद् धातुयोगे सुपि इति सप्तम्या विभक्त्यां निर्दिष्टम् अस्ति, इत्यस्य उपपदसंज्ञा भवति, इत्यस्य अर्थः भवति सुबन्ते उपपदे सति क्यप् च प्रत्यय विधीयते। अनुवृत्तिः अपि अस्ति, तो उपपदे अनुपसर्गे सति इति भवति। तो अनुपसर्ग इति यदा वर्तते वद् धातोः सुबन्ते उपपदे अनुपसर्गे इति भवति। निमित्तानि अनुपसर्ग उपपदसंज्ञा यदि सुबन्तं पदम् अस्ति अनुपसर्ग सहित वद् धातु भवेत्, तत्र क्यप् विधीयते वा यत् प्रत्यय विधीयते इति अस्ति। चकारात् यच्च तो चकारात् यत् इति प्रत्यय विधीयते। तो अस्माकम् उदाहरणमस्ति ब्रह्मोद्यं ब्रह्मवद्यम्। एकक्षणं भगिनि, एकक्षणम्। एतावत् बहु समीचीनं, सम्यक्तया उक्तवती। एकमेव अहं स्पष्टीकर्तुम् इच्छामि। यदा वयं स्पष्टीकुर्मः तदानीं यथा काशिकाकारः लिखति तदा वयं न वदामः सुबन्ते उपपदे अनुपसर्गे इति वयं वदामः चेत् तत्र अस्माकं भ्रमः भवति। अतः कथं वक्तव्यम् इति चेत् सुबन्ते उपपदे उपसर्गभिन्ने सुबन्ते उपपदे इति वयं वदामः। उपसर्गभिन्ने सुबन्ते उपपदे। उपसर्गभिन्ने इत्युक्ते तत्र परिदासः, अत्र किञ्चित् पदं भवेत्, तत्तु उपसर्गः न भवेत्। समासश्च अर्थं भवति उपसर्गभिन्ने, न तु उपसर्ग न भवेत् इति अस्ति इति वदति चेत् तदानीं स्पष्टता भवति। पुनः वदामि, उपपदे उपसर्गभिन्ने सति सुबन्त उपपद संज्ञक उपसर्गभिन्ने सति क्यप् वा क्यप् च यत् प्रत्यय विधीयते। चकारात् इति समुच्चार्थे यत् अपि गृह्यते तत्र। अस्माकम् उदाहरणम् अस्ति ब्रह्मोद्यं ब्रह्मवद्यं। ब्रह्मयोगवद् योग क्यप्, तो तत्र क्यप् अत्र ककार पकारस्य संज्ञा भवति अवशिष्यते। क्यप् प्रत्यय इति कित् अस्ति, अत्र वचि स्वपि इति सूत्रेण सम्प्रसारणं भवति, वकारस्य स्थाने उकार आगच्छति। तो ब्रह्मयोग
उद्य इति भवति तो तदनन्तरम् आद्गुणनेन अकारोकारत ओकार भवति तो ब्रह्मोद्यम् इति पदं निष्पद्यते यदि यत् प्रत्यय अस्ति तत् केवलं ब्रह्मयोग वद् योग य इति भवति तत्र तकारस्य संज्ञा अस्ति तो तत्र वद्यम् इति भवति सो सदा मकार इति नपुंसकलिङ्गे इति वक्तव्यं किं भगिनि ब्रह्मोद्यं ब्रह्मवद्यम् इति नपुंसकलिङ्गं सूचयति आमां नपुंसकलिङ्गमेव इत्युक्ते अत्र सर्वत्र कृत् प्रत्ययप्रकरणे चित्तप्रयोगः एव प्रमाणं पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे लिङ्गस्य विषये अपि एतादृश शब्दः अस्ति चेत् तथा नपुंसकलिङ्गप्रयोगः एव अत्र वेदेषु दृश्यते ब्रह्मोद्यं ब्रह्मवद्यम् इति तथैव द्वितीय उदाहरणम् अस्ति सत्योद्यं सत्यवद्यं सत्य इदानीं भवती सुबन्तम् उपपदसंज्ञक उपसर्गभिन्न पदं तो इति सत्ययोग क्यप् इत्यस्मात् य पुनः सम्प्रसारणं तो सत्योद्यं सत्ययोग यत् तत्र य तो सत्यवद्यम् इति भवति समीचीनं भगिनि इति एकः तत्र किञ्चित् आस्वादः जातः उपपदसमासः कथं भवति इति ब्रह्मोद्यम् इति एकम् उपपदसमासः ब्रह्मवद्यम् इति अपि तथैव उपपदसमासः ब्रह्म इति उपपदं वद् धातुतः प्रत्ययस्य विधानं ब्रह्म इति उपपदं वर्तते इति कृत्वा नो चेत् केवलम् उद्यं वद्यम् इति न भवति अनेन सूत्रेण अस्तु अत्रैव स्थगनं कुर्मः अत्र समीचीनं सम्यक् अत्र तु शताधिकसूत्राणि सन्ति अतः बहुवारपर्यन्तम् अत्रैव वयं भवामः एतत् वयं पठामः चेत् अत्र कृदधिकारे बहु किमपि वयं पठिष्यामः अत्र कृदधिकारे बहु किमपि अनेन एव सम्पूर्ण्यते इत्युक्ते तृतीयाध्याये चतुर्थाध्याये बहुधा अस्माकम् अभ्यासः जायते तदनन्तरम् अवशिष्टाः ये सन्ति तत्तु अनन्तरं कदाचित् पठिष्यामः अस्तु अस्तु तर्हि धन्यवादः नमस्कारः धन्यवादः भगिनि धन्यवादः धन्यवादः भगिनि धन्यवादः भगिनि नमस्कारः नमस्कारः